नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते ते नमस्ते गरुडारूढे डोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तुते ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्महारौद्रे महालक्ष्मी महोदरे सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्तिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्मैष्टकं स्तोत्रं यः पटेद्भक्तिमन्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पटेन् नित्यं धनधान्यसमन्वितः त्रिकालं यः पटेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्नवरदाशुभ